नमस्कारः। संस्कृतभाषायाः व्याकरणस्य अनुशिक्षणे स्वागतम्। अद्य वयं सन्धिः इति विषयं पठामः। सन्धिः इत्यत्र अनेके प्रकाराः सन्ति। अनुशिक्षणस्य अस्मिन् भागे स्वरसन्धिः इति विषयम् अवलोकयामः। पश्यत, अत्र पदद्वयमस्ति, देव आलयः इति। अहं वेगेन उच्चारामि, देव आलयः, देव आलयः, देवालयः। अत्र वकारस्य आकारस्य च मेलनेन वा इति परिवर्तनम् अभवत् किल। अत्रापि पदद्वयं पश्यत, अस्ति अत्र इति। अस्ति अत्र, अस्ति अत्र, अस्ति अत्र, अस्त्यत्र, अस्त्यत्र। अत्रापि ति आ इत्यनयोः मेलनम् अभवत्, त्या इति परिवर्तनम् अभवत्। एवं पदयोः अथवा अक्षरयोः मेलनेन परिवर्तनं भवति किल। एतदेव सन्धिः इत्युच्यते। अयि छात्राः, एतावत्पर्यन्तं भवद्भिः पठितं यत् वर्णानां योगेन शब्दाः भवन्ति, यथा व, आ, ऋ, ष, आ इति। एतेषां वर्णानां योगेन वर्षा इति भवति। व, इ, द, व, आ, न इति। एतेषां वर्णानां योगेन विद्वान् इति भवति। अधोलिखितान् वर्णान् योजयित्वा शब्दनिर्माणं कुरुत। व, इ, द, य, आ, ल, आ, य, अः इति। एतेषां वर्णानां योगेन कः शब्दः भवति? एतेषां वर्णानां योगेन विद्यालयः इति शब्दः भवति। ग, ऋ, आ, म, आ, म इति। एतेषां वर्णानां योगेन कः शब्दः भवति? एतेषां वर्णानां योगेन ग्रामम् इति शब्दः भवति। अ, ग, आ, च, छ, आ, त, आ इति। एतेषां वर्णानां योगेन कः शब्दः भवति? एतेषां वर्णानां योगेन अगच्छत् इति शब्दः भवति। ज, इ, ज, ञ, आ, स, आ इति। एतेषां वर्णानां योगेन कः शब्दः भवति? एतेषां वर्णानां योगेन जिज्ञासा इति शब्दः भवति। क, ष, आ, त, र, इ, य, आ इति। एतेषां वर्णानां योगेन कः शब्दः भवति? एतेषां वर्णानां योगेन क्षत्रियः इति शब्दः भवति। उपरि लिखितेषु शब्देषु भवन्तः पश्यन्ति यत् ये स्वराः सन्ति तेषां मेलनं व्यञ्जनैः सह जातमस्ति। एषः वर्णसंयोगः भवति। एवमेव अधोलिखितानि पदानि वर्णसंयोगेन योजयत। यथा ग्रामम्, अगच्छत्। अत्र वर्णसंयोगेन कः शब्दः भवति? अत्र वर्णसंयोगेन ग्राममगच्छत् इति शब्दः भवति। अत्र मु, आ इति वर्णद्वयस्य संयोगेन मकारः भवति। धनम् आनयति। अत्र वर्णसंयोगेन धनमानयति इति शब्दः भवति। अत्र कयोः वर्णयोः संयोगः भवति? अत्र मु, आ इति अनयोः वर्णयोः संयोगः भवति। संस्कृतम् अधीते। अत्र वर्णसंयोगेन कः शब्दः भवति? अत्र वर्णसंयोगेन संस्कृतमधीते इति शब्दः भवति। ग्रन्थम् अधीतवान्। अत्र वर्णसंयोगेन कः शब्दः भवति? अत्र वर्णसंयोगेन ग्रन्थमधीतवान् इति शब्दः भवति। विद्यालयम् आगतः। अत्र
वर्णसंयोगेन कः शब्दः भवति? अत्र वर्णसंयोगेन विद्यालयमागतः इति शब्दः भवति। पठितुम् इच्छति, अत्र वर्णसंयोगेन कः शब्दः भवति? अत्र वर्णसंयोगेन पठितुमिच्छति इति शब्दः भवति। धनार्थम् अगच्छत्, अत्र वर्णसंयोगेन कः शब्दः भवति? अत्र वर्णसंयोगेन धनार्थमगच्छत् इति शब्दः भवति। अत्र व्यञ्जनवर्णस्य स्वरवर्णस्य च संयोगः जातः अस्ति। अत्र तु केवलं वर्णसंयोगः अस्ति। इदानीम् अधोलिखितं पदद्वयं पश्यत। हिम आलयः, विद्या आलयः। अत्र हिमशब्दे कः अन्तिमः वर्णः? एवमेव विद्याशब्दे कः अन्तिमः वर्णः? वर्णविश्लेषं कृत्वा पश्यामः। हिम ह इ म आ, अत्र अन्तिमवर्णः आ इति अस्ति। विद्या व इ द य आ, अत्र अन्तिमवर्णः आ इति अस्ति। एवमेव आलयः इति शब्दे कः पूर्ववर्णः? अत्र वर्णविभागं कृत्वा पश्यामः। आ ल अ य अः, अत्र आ इति पूर्ववर्णः अस्ति। इदानीं पदद्वयं योजयामः। हिम आलयः इत्यत्र हिम अ आ लयः, अत्र अन्तिमवर्णस्य आ इत्यस्य पूर्ववर्णस्य आ इत्यस्य च योगेन आ इति भवति। तयोः मेलनेन हिमालयः इति भवति। विद्या आलयः इत्यत्र विद्य आ लयः, अत्र अन्तिमवर्णस्य आ इत्यस्य पूर्ववर्णस्य आ इत्यस्य च योगेन आ इति भवति। मेलनेन विद्यालयः इति भवति। इदानीं वयं दीर्घसन्धिविषयं पश्यामः। अधोलिखिततालिकां पश्यत। अकारस्य अकारस्य च अर्थात् ह्रस्व अकारद्वयस्य संयोगेन दीर्घः आकारः भवति। ह्रस्व अकारस्य आकारस्य च संयोगेन दीर्घः आकारः भवति। आकारस्य अकारस्य च संयोगेन अपि दीर्घः आकारः भवति। आ इति वर्णद्वयस्य संयोगेन अपि आकारः एव भवति। संक्षेपेण एषा प्रक्रिया एवं प्रकारेण अपि द्रष्टुं शक्यते। इकारस्य इकारस्य च अर्थात् ह्रस्व इकारद्वयस्य संयोगेन दीर्घः ईकारः भवति। ह्रस्व इकारस्य ईकारस्य च संयोगेन दीर्घः ईकारः भवति। ईकारस्य इकारस्य च संयोगेन अपि दीर्घः ईकारः भवति। ई इति वर्णद्वयस्य संयोगेन अपि ईकारः एव भवति। संक्षेपेण एषा प्रक्रिया एवं प्रकारेण अपि द्रष्टुं शक्यते। उकारस्य उकारस्य च अर्थात् ह्रस्व उकारद्वयस्य संयोगेन दीर्घः ऊकारः भवति। ह्रस्व उकारस्य ऊकारस्य च संयोगेन दीर्घः ऊकारः भवति। ऊकारस्य उकारस्य च संयोगेन अपि दीर्घः ऊकारः भवति। उ इति वर्णद्वयस्य संयोगेन अपि ऊकारः एव भवति। संक्षेपेण एषा प्रक्रिया एवं प्रकारेण अपि द्रष्टुं शक्यते। ऋकारस्य ऋकारस्य च अर्थात् ह्रस्व ऋकारद्वयस्य संयोगेन दीर्घः ऋकारः भवति। ह्रस्व ऋकारस्य ऋकारस्य च संयोगेन दीर्घः ऋकारः भवति।
ऋकारस्य ऋकारस्य च संयोगेन अपि दीर्घः ऋकारः भवति। ऋ इति वर्णद्वयस्य संयोगेन अपि ऋकारः एव भवति। संक्षेपेण एषा प्रक्रिया एवं प्रकारेण अपि द्रष्टुं शक्यते। एवं सर्वत्र परिणामरूपेण दीर्घः वर्णः एव भवति इति कारणात् एषः सन्धिः दीर्घसन्धिः इति उच्यते। इदानीं यूयम् उपर्युक्तां तालिकां दृष्ट्वा अधोलिखितपदेषु सन्धिं कुरुत। यथा सूर्यास्तः इति पदे सूर्या इति पूर्वपदम् अस्ति, अस्तः इति च उत्तरपदम् अस्ति। अत्र पूर्वपदस्य अन्तिमस्वरः कः अस्ति? पूर्वपदस्य अन्तिमस्वरः आ इति अस्ति। उत्तरपदस्य पूर्वस्वरः कः अस्ति? उत्तरपदस्य पूर्वस्वरः आ इति अस्ति। अकारस्य अकारस्य च योजनेन कः सन्धिस्वरः भवति? अकारस्य अकारस्य च योजनेन आ इति सन्धिस्वरः भवति। तर्हि सूर्य अस्तः इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन सूर्यास्तः इति सन्धिपदं भवति। भाण्डागारः इति पदे भाण्ड इति पूर्वपदम् अस्ति, आगारः इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः आ इति अस्ति, उत्तरपदस्य पूर्वस्वरः आ इति अस्ति। अकारस्य आकारस्य च योजनेन आ इति सन्धिस्वरः भवति। तर्हि भाण्ड आगारः इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन भाण्डागारः इति सन्धिपदं भवति। विद्यार्थी इति पदे विद्या इति पूर्वपदम् अस्ति, अर्थी इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः आ इति अस्ति, उत्तरपदस्य पूर्वस्वरः आ इति अस्ति। आकारस्य अकारस्य च योजनेन आ इति सन्धिस्वरः भवति। तर्हि विद्या अर्थी इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन विद्यार्थी इति सन्धिपदं भवति। सुखार्थी इति पदे सुख इति पूर्वपदम् अस्ति, अर्थी इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः आ इति अस्ति, उत्तरपदस्य पूर्वस्वरः आ इति अस्ति। अकारस्य अकारस्य च योजनेन आ इति सन्धिस्वरः भवति। तर्हि सुख अर्थी इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन सुखार्थी इति सन्धिपदं भवति। महाशयः इति पदे महा इति पूर्वपदम् अस्ति, आशयः इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः आ इति अस्ति, उत्तरपदस्य पूर्वस्वरः आ इति अस्ति। आकारस्य आकारस्य च योजनेन आ इति सन्धिस्वरः भवति। तर्हि महा आशयः इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन महाशयः इति सन्धिपदं भवति। हरीच्छा इति पदे हरि इति पूर्वपदम् अस्ति, इच्छा इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः इ इति अस्ति, उत्तरपदस्य पूर्वस्वरः इ इति अस्ति। इकारस्य इकारस्य च योजनेन इ इति सन्धिस्वरः भवति। तर्हि हरि इच्छा इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन हरीच्छा इति सन्धिपदं भवति। मुनीशः इति पदे मुनि इति
पूर्वपदम् अस्ति। ईशः इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः इ इति अस्ति। उत्तरपदस्य पूर्वस्वरः ई इति अस्ति। इकारस्य ईकारस्य च योजनेन ई इति सन्धिस्वरः भवति। तर्हि मुनि ईशः इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन मुनीशः इति सन्धिपदं भवति। प्रतीक्षा इति पदे प्रति इति पूर्वपदम् अस्ति। ईक्षा इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः इ इति अस्ति। उत्तरपदस्य पूर्वस्वरः ई इति अस्ति। इकारस्य ईकारस्य च योजनेन ई इति सन्धिस्वरः भवति। तर्हि प्रति ईक्षा इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन प्रतीक्षा इति सन्धिपदं भवति। रजनीशः इति पदे रजनी इति पूर्वपदम् अस्ति। ईशः इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः ई इति अस्ति। उत्तरपदस्य पूर्वस्वरः ई इति अस्ति। ईकारस्य ईकारस्य च योजनेन ई इति सन्धिस्वरः भवति। तर्हि रजनी ईशः इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन रजनीशः इति सन्धिपदं भवति। गुरूपदेशः इति पदे गुरु इति पूर्वपदम् अस्ति। उपदेशः इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः उ इति अस्ति। उत्तरपदस्य पूर्वस्वरः उ इति अस्ति। उकारस्य उकारस्य च योजनेन उ इति सन्धिस्वरः भवति। तर्हि गुरु उपदेशः इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन गुरूपदेशः इति सन्धिपदं भवति। वधूत्सवः इति पदे वधू इति पूर्वपदम् अस्ति। उत्सवः इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः उ इति अस्ति। उत्तरपदस्य पूर्वस्वरः उ इति अस्ति। ऊकारस्य उकारस्य च योजनेन उ इति सन्धिस्वरः भवति। तर्हि वधू उत्सवः इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन वधूत्सवः इति सन्धिपदं भवति। पितॄणम् इति पदे पितृ इति पूर्वपदम् अस्ति। ऋणम् इति च उत्तरपदम् अस्ति। पूर्वपदस्य अन्तिमस्वरः ऋ इति अस्ति। उत्तरपदस्य पूर्वस्वरः ऋ इति अस्ति। ऋकारस्य ऋकारस्य च योजनेन ऋ इति सन्धिस्वरः भवति। तर्हि पितृ ऋणम् इति पदद्वयस्य योजनेन किं सन्धिपदं भवति? पदद्वयस्य योजनेन पितॄणम् इति सन्धिपदं भवति। पश्यन्तु अ इ उ ऋ इति एते दीर्घस्वराः सन्ति। अतः यत्र स्वराणां योगेन दीर्घस्वरः भवति तत्र दीर्घसन्धिः इति कथ्यते। एतस्य सन्धेः अपरं नाम सवर्णदीर्घसन्धिः इत्यपि भवति। अत्र कानिचन पदानि सन्ति। एतानि पदानि दीर्घसन्धियुक्तानि सन्ति। यथा हरीशः, वैद्यालयः, अर्जुनायुधं, मातॄणं, पाठालयः। यत्र यत्र दीर्घवर्णः अस्ति तत्र सर्वत्र सन्धिः अस्ति इति न चिन्तनीयम्। यथा कपाटिका, अत्र पा इति दीर्घः वर्णः, किन्तु अत्र सन्धिः नास्ति। कप आटिका इति
सन्धिविच्छेदः कर्तुं न शक्यते। शरीरम् इत्यत्र शरीरम् इति पदविभागः कर्तुं न शक्यते, यतः अत्र कप शरीरम् इत्यादि पदानि न भवन्ति, यतः एतानि अर्थरहितानि भवन्ति। यत्र अर्थयुक्तं पदं भवति तादृशस्थले एव पदविभागः करणीयः, यथा श्रीशः इति। एतेषु पदेषु सन्धिविच्छेदं प्रदर्शयत। देवालयः, अत्र कः सन्धिच्छेदः? अत्र वा इत्यत्र दीर्घत्वम् अस्ति। अत्र देवा आलयः इति सन्धिच्छेदः। धर्मात्मा, अत्र कः सन्धिच्छेदः? अत्र धर्म आत्मा इति सन्धिच्छेदः। मधुरालापः, अत्र कः सन्धिच्छेदः? अत्र मधुर आलापः इति सन्धिच्छेदः। दीर्घसन्धौ आकारः भवति, यथा विद्यालयः, कार्यालयः इहास्ति। ईकारः भवति, यथा वाणीशः, महतीच्छा। ऊकारः भवति, यथा शिशु उत्सवः, शिशूत्सवः। ऋकारः भवति, यथा पितृ ऋणं, पितॄणम्। एतावता वयं सन्धिपाठे स्वरसन्धिविषयान्तर्गतं दीर्घसन्धिः इति विषयं पठितवन्तः। अग्रिमभागे पुनर्मिलामः। धन्यवादः।